महाकायं सूर्यकोटि समप्रभां निर्विघ्नं कुरु देवं सर्वकार्येषु सर्वदाः। ॐ निर्वृताय रतिरेकमासनं सदाधाने गायत्रे नमः। ॐ हिरण्यो नमः। हिरण्यो नमः काङ्गच्छः असुति पूर्वजातः स्त्री पुराणं सचः दामितं प्रजभ्यो नमः। सर्वसिद्धिभ्यो नमः काङ्गच्छः गङ्गाजलभ्यो नमः। ॐ गङ्गाः सिन्धु सरस्वती कावेरी तर्मन्दचरुणका चित्रा भगवती महासर्वकान्ति। ॐ गङ्गाः सिन्धु सरस्वती कावेरी चर्मन्दचरुणका चित्रा भगवती महासर्णोदे चित्रकोलागुणके पूर्णा पूर्णा जलसहिताः कुर्वन्ति मङ्गलं खण्डत्वाहं खण्डत्वाहं पुरहन्ते ये पुरस्त्रीम् एवं न दुर्गस्तहं खण्डत्वाहं समुद्रामे तस्याः गौरी गणेश्वराय नमः। खण्डत्वाहं समुद्रामे वस्त्रयुगाहं समायुक्तमं स्वर्णपात्रे शतं जलं मया भक्तनिवेदितायां गोपत्रभ्यो नमः। वस्त्रयुगाहं समायुक्तमं स्वर्णपात्रे शतं जलं मया भक्तनिवेदितायां गोपत्रभ्यो नमः। काङ्क्षितायां संवते नानापुष्पाणि यथा काले भवानी च पुष्पाञ्जलि मया दत्तां गृहाणां परमेश्वरः धूपं तस्याः मल्लिकायाः मल्लिकानि सुगन्धानि प्रभो मया भूतानि च अहं पुष्पाहं समर्पयामि याफलजानां बृहस्पते सुतायां एतो फलं श्रीफलभ्यो नमः। तस्याः अहं सर्वोत्पन्नः तनुवानि गोत्रोत्पन्नः तस्य यजमानस्य तु नमः। पङ्कज रामनामस्य धर्मपत्न्यार्थे किरण नाम यजमानस्य ऋतुफलं श्रीफलभ्यो नमः। सकुटुम्ब सपरिवारस्य इष्टबन्धुबान्धवसहितार्थे नमः। नारिकेलभ्यो नमः। तस्याः पितायामिभ्यो नमः। हीरानाम यजमानस्य सूरजमुखी नाम यजमानस्य सात्पति नाम यजमानस्य ज्येष्ठभ्रातारं तस्य मातायामिभ्यो ज्येष्ठमाताः मीना नाम। पान्तरे बहुषडाः स्वपान्तिपान्तरे। वसते सर्वदा तस्य तिलकभ्यो नमः। शान्तुष्टायां सम्पदते धूपं स्वाहा दीपं सुधाय नमः। धूपं दीपान्तरे बहुषडाः शान्ताकारं भुजगशयनं पद्मनाभं नैवेद्यार्थे नमः। नैवेद्यार्थे नमः। शान्तुष्टायां समदर्शनाथे शोधकं जलं समग्रमेवादि ग्राहयोगलनकशिष्टायां पूर्णायां पूर्णायां एव ज्ञापयाहं गोब्राह्मणाय शवं भवतु नद्यपादां ते जगन्नाथ पूजनक्रमकाले शुभायोर्भवतु शुभायोर्भवतु शुभायोर्भवतु। शुभदतां चैवं सिन्दूरं कृतवेदाहं गन्धदुराधर्तानि सपुष्टाकरे ईश्वर सर्वभूतानां प्रियः गन्धभ्यो नमः। तायां सम्पदते मल्लिकानि सुगन्धानि मल्लिकानि प्रभो मया भूतानि च अहम्। परिवार ला हमर घर ला हमर गाँव ला समझ पूजा पाठ साफ तरह और। सर्वकामना परिपूर्णार्थे दानदृष्टायां सम्भवते चन्दनस्य महापुण्यम्। ॐ तस्याहं ॐ चन्दनस्य महापुण्यं पवित्रपापनाशनम् अवधारणे नित्यं प्रतिवसते सर्वदा तत्तिलकं ललाटपटले प्राप्तस्तवेके नासाग्रे उर्मोदिकं वेणुकरे कङ्कणं सर्वाङ्गादिचन्दनस्य सुरलितकण्ठमुक्तावली दानगेन्द्रो महाबलं तेन त्वाहं नानां रक्षमाञ्चलभमाञ्चलहं हस्तेन बिल्वस्त्रहं संवरते सर्वकामान् परिपूर्णार्थिः सन्तुष्टायां संवरतेः कस्तूरी तिलकं ललाटपटले वस्त्रपटले केस्तुभं नरसागरे गोमुतिकं वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्द्रस्य। ॐ कस्तूरी तिलकं ललाटपटले वस्त्रपटले केस्तुभं नरसागरे गोमुतिकं वेणुकरे। 33 कोटि देवी देवता की, बाके बिहारी की, और ठाकुर भगवान की, आनंद की। नमः ईश्वराय। ओम नमः।